18வது దశకం కపిలగీతై సాంత్రానందరాగం అష్టపది రాగం. మధురిక గుణశక్తా బంధుకృత్వేష్వసక్తా మమ భృతు బృందే భక్తియోగస్తు శక్తిం మహదనుకమలభ్యా భక్తిరేవాత్ర సాధ్యా కపిలధనుర్జిత్వం దేవకూత్యైన కాదీహి ప్రకృతి మహదహంకారా చ మాత్రాశ్చ భూతాన్యపి कृतविदसाक्षी पुरुष पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलधनुर्जित्वं देवहूत्यैन कादीः प्रकृतिगतगुणौकैः नाज्यते पुरुषोऽयं यति तु सजति तस्यां तद्गुणास्तं भजेरन् मतनु भजन तत्त्वालोचनै साभ्यमेयात् कपिलधनुर्जित्वं देवहूत्यैन कादीः विमलमतिरुपाद्यै आसनाद्यै मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्गं रुचितुलिततमालं शीलयेतानुवेलं कपिलधनुर्जित्वं देवहूत्यैन कादीः मम गुणगणलीला कर्णनैकीर्तनाद्यै मयि सुरसरितोक प्रख्यचित्तानुवृत्तिः भवति परमभक्ति साहि मृत्योर्विजेत्री कपिलधनुर्जित्वं देवहूत्यैन कादीः अहह बहुलहिंसा सञ्चितात्तै कुटुम्बं प्रतिदिनमनुपुष्णन् श्रीजितो बाललाली विशतिः गृहशक्तो यादनां मय्यभक्तः कपिलधनुर्जित्वं देवहूत्यैन कादीः युवति जठरकिन्नो जातभोज्योपकाण्ठे रसवचलितबोध पीठयोल्लङ्घ्य बाल्यम् पुनरपि पथमुख्येत्येव तारुण्यकाले कपिलधनुर्जित्वं देवहूत्यैन कादीः पितृसुरगणयाजी धार्मिको यो गृहस्थ स च निपतति काले दक्षिणात्वोपकामी मयि निहितमकामं कर्मदूतात् पदार्थं कपिलधनुर्जित्वं देवहूत्यैन कादीः इति सुविदितवेद्यं देवहे देवहूतिं कृतधनुतिमनुगृह्य त्वं गतो योगिशङ्कैः विमलमति हतासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्राकृतिच्छां परम किमु बहूत्या त्वत्पादाम्बोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु धृतां त्वं तत्त्वदूयामयान्मे गुरुपवनपुरेश त्वयि पादस्तव भक्तिं सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।